तस्यावसन् गृहे आवीक्षितस्य कामप्रेत् विश्वे देवाः सभासदैति ॐ विषवातश्चक्षुरुतद्विषवातो मूकोद्विषवातो बाहुरुतद्विषवातस्पात् सम्बाहुभियान् धामते सम्पाततरैर्द्या वा भूमि जनयन् देव एकः ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् ॐ नमो भगवते उत्तमश्लोकाय नमः आर्यलक्षणशीलव्रताय नमो शिक्षितात्मन उपासितलोकाय नमः साधुवादनिदर्शनाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः श्रीमद्भगवच्चरणचञ्चरीका मुमुक्षुरुपासकाभिमतानुरूप गुणविभवैश्वर्यशीलाद्यनवधिक अतिशय असङ्ख्यकल्याणगुणगणम् अप्रमेयकृपारत्नाकरम् भगवन्तम् श्रीरामचन्द्रम् शरणमहम् प्रपद्ये।